डॉक्टर दुर्गेश पाठक महोदयः अत्र समुपस्थितः भवतः सर्वान् अध्यापयितुम् अतः अस्मिन् अवसरे दुर्गेश पाठक महोदयस्य अहं बहुशः स्वागतं विदधामि। अनन्तरं च अस्यां कार्यशालायाम् अस्माकं मान्याः अस्य कार्यक्रमस्य प्राणभूताः सभाध्यक्ष महोदयाः आगमिष्यन्ति। संयोजक महोदयाः शान्ताः मृदुस्वभावाः डॉक्टर रामपूजन पांडे महोदयाः अपि शीघ्रमेव सम्बद्धाः भविष्यन्ति। तेषामपि अस्मिन् अवसरे स्वागतं विदधामि। अन्येषां सर्वेषां स्वागतं विधाय इदानीम् अयं कार्यक्रमः शीघ्रमेव समारभे अमुं कार्यक्रमं समारभे। अतः तदर्थम् अहम् आह्वयामि डॉक्टर दुर्गेश पाठक महोदयम् आगत्य पक्षता लक्षणं स्वीकृत्य सर्वान् अध्यापयतु इति। विद्वान् आचार्य डॉक्टर दुर्गेश पाठक महोदयः जगद्धितां इक्षित दिव्य कीर्तिं भक्तिप्रदां विश्वजनैकवन्द्यां ओंकार मूर्तिं सुविशुद्ध चित्तां विद्यास्वरूपां शरणं प्रपद्ये। सर्वेभ्यो नमो नमः। इदानीम् अंतर्जाल माध्यमेन अस्यां न्यायशास्त्र स्वाध्याय कार्यशालायां न्यायशास्त्रम् अवगन्तुं समुपस्थिताः प्रतिभावन्तः समेपि छात्राः विद्वांसः मित्राणि च। तत्र विदितचरम् एव भवतां समेषां न्यायशास्त्र मुक्तावल्याः न्यायसिद्धान्त मुक्तावल्याः अनुमानखण्डं समाश्रित्य इयं न्यायशास्त्र स्वाध्याय कार्यशाला दिनचतुष्टयात् प्रवर्तते। अद्य गुरुचरण कमलेषु प्रणतिथिं समर्प्य अहं भवतां समेषां मोदाय अनुमानखण्डान्तर्गतं पक्षता स्वरूपं यथामति प्रस्तोतुं चेष्टे। न्यायशास्त्रस्य प्रधानतमो विषयः अनुमान प्रमाणरूपः। अस्य अनुमानस्य सविस्तरं सरसं सुबोधं च निरूपणं मुक्तावलीकृता विश्वनाथेन अकारि। तत्र अनुमान निरूपणावसरे तैः उक्तं व्यापारस्तु परामर्शः करणं व्याप्तिः भवेत् अनुमायाम्। अत्र पाठक्रमात् अर्थक्रमो बलीयान् इति रीत्या अनुमितौ व्याप्तिज्ञानं करणं परामर्शो व्यापारः भवति इति क्रमेण योजनीयम्। अत्र अनुमितौ व्यापारस्वरूपस्य परामर्शस्य लक्षणं किम् इति जिज्ञासायां तैः उक्तं व्याप्यस्य पक्षपटित्वधीः परामर्श उच्यते इति। व्याप्यस्य अर्थात् व्याप्तिविशिष्टस्य हेतोः यत् पक्षपटित्वं तद् ज्ञानं परामर्शो भवति। अत्र परामर्शघटकीभूतं पदार्थद्वयं व्याप्तिः पक्षधर्मता च। पक्षपटित्वं नाम पक्षधर्मता। अत्र परामर्शनिरूपणानन्तरम् उपोद्घातसंगत्या व्याप्तेः निरूपणं कृतम्। तदनन्तरम् उपोद्घातसंगत्या एव पक्षतायाः निरूपणम् अपि कृतम्। तत्र उपोद्घातत्वं नाम प्रकृतार्थोपपादकत्वं। यद्यपि अत्र प्रकृतपदार्थोऽस्ति परामर्शः, यतोहि परामर्शस्य निरूपणम् अस्ति, अतः प्रकृतपदार्थः परामर्शः। तथापि
परामर्श घटकतया पक्षधर्मता पदार्थोऽपि प्रकृतपदार्थः प्रकृतोपपादकत्वम् अत्र पक्षधर्मत्वोपपादकं भवति। पक्षधर्म उपपादकत्वं नाम स्वविषयज्ञानोपयोगित्वं। पक्षधर्मत्वोपपादकत्वं नाम पक्षधर्मता विषयज्ञानोपयोगित्वं। सम्प्रति पक्षता निरूपणेन पक्षतायां ज्ञातायां पक्षताश्रय वृत्तित्वरूपं पक्षधर्मत्वमपि ज्ञायते। अतः इदं पक्षता निरूपणं पक्षधर्मत्वोपपादकम्। एतदर्थम् उपोद्घातसंगत्या पक्षतायाः निरूपणं सम्प्रति क्रियते। अत्र मध्ये इयम् आशंका भवति, परामर्शनिरूपणानन्तरं परामर्शनिरूपणाव्यवहितोत्तरकाले पक्षतायाः निरूपणं नास्ति। तत्र मध्ये व्याप्तिपदार्थस्य निरूपणमस्ति। अर्थात् परामर्शनिरूपणानन्तरं निरूपणाव्यवहितोत्तरकाले व्याप्तिपदार्थस्य निरूपणमस्ति, तदव्यवहितोत्तरकाले पक्षतायाः निरूपणमस्ति। अतः व्याप्तिनिरूपणानन्तरं पक्षतानिरूपणेऽपि कापि संगतिः स्वीकर्तव्या। साधसंगतिः का तत्र उच्यते, व्याप्तिनिरूपणानन्तरं पक्षतानिरूपणे एककार्यप्रयोजकत्वसंगतिः अस्ति। अत्र प्रयोजकत्वं जनकजनकतावच्छेदकसाधारणं स्वीकर्तव्यम्। अनुमितिं प्रति पक्षता साक्षात् कारणं भवति, व्याप्तिस्तु कारणतावच्छेदिका। यतोहि अनुमितिं प्रति व्याप्तिज्ञानं कारणं, तत्र व्याप्तिज्ञानविषयीभूता व्याप्तिः भवति। ज्ञानविषयाणां ज्ञानावच्छेदकत्वनियमात् तत्र व्याप्तिः अनुमितिकारणतावच्छेदिका। तथापि अनुमितिरूप एककार्यप्रयोजकत्वं व्याप्तेः पक्षधर्मतायाश्च वर्तते। अतः व्याप्तिनिरूपणानन्तरम् एककार्यप्रयोजकत्वसंगत्या पक्षतायाः निरूपणं क्रियते। अत्र मूले पक्षतायाः स्वरूपं कारिकारूपेण उच्यते। सिसा धैषया शून्या सिद्धिः यत्र न विद्यते स पक्षः तत्र वृत्तित्वज्ञानात् अनुमितिर्भवेत्। सिसाधैषा नाम साधयितुम् इच्छा, तया शून्या अर्थात् तदभाव विशिष्टा, सिद्धिर्नाम साध्यवत्ता निश्चयः। अर्थात् सिसाधैषा भाव विशिष्टा या सिद्धिः, सा सिद्धिः यत्र नास्ति सः पक्षो भवति। तत्र वृत्तित्वज्ञानं परामर्शः। तस्मात् परामर्शात् अनुमितिः भवति इति तु कारिकार्थः। अत्र पक्षतायाः लक्षणं स्पष्टतया मूले कारिकायां नोक्तम्। अतः व्याख्यानावसरे पक्षतायाः स्पष्टं लक्षणम् अत्र उच्यते। सिसाधैषा विरह विशिष्ट सिद्धिभावः पक्षता इति। अत्र इदं बोध्यं यत्र बह्निव्याप्य धूमवान् पर्वतः इति परामर्शो भवति, तदनन्तरक्षणे पर्वतो बह्निमान् इति अनुमितिः उत्पद्यते। परन्तु यदि अनुमितेः प्राक्काले पर्वतो बह्निमान् इति साध्यसिद्धिः अस्ति चेत्, साध्यनिश्चयो अस्ति चेत् पर्वतो बह्निमान् इति अनुमितेः उत्पत्तिर्न भवति। कथं कुतः उत्पत्तिर्न भवति? तत्र उच्यते अनुमानश्च प्रयोजनमस्ति पर्वते बह्निमत्ता निश्चयः। यदि पर्वते बह्निमत्ता निश्चयः अनुमितेः प्रागेव सम्भवति चेत् अनुमितिः निष्प्रयोजना भविष्यति। अतः यत्र बह्निमत्ता निश्चयः अस्ति, साध्यसिद्धिः अस्ति, तत्र अनुमितिः निष्प्रयोजना सति नोत्पद्यते। अतः अनुमितिं प्रति सिद्धिः प्रतिबन्धिका भवति इति स्वीकर्तव्यम्। सिद्धिः प्रतिबन्धिका भवति चेत् सिद्धभावः कारणं। यतोहि प्रतिबन्धकत्वं नाम कारणीभूता भाव प्रतियोगित्वं प्रतिबन्धकत्वम्।
अत्र सिद्धभावः अनुमितिं प्रति कारणम्। अयं सिद्धभाव एव वस्तुतः पक्षता। परन्तु यत्र परामर्शोऽस्ति सिद्धिः अपि अस्ति, अर्थात् बह्निव्याप्य धूमवान् पर्वतः इति परामर्शः वर्तते। तत्र पर्वतो बह्निमान् इति सिद्धिः यदि अस्ति, तदुत्तरक्षणे अथवा तत्क्षणे एव पर्वते बह्निर्मितिर्मे जायताम् इत्याकारिका सिसाधीशा अस्ति, तदुत्तरक्षणे अनुमितेः उत्पत्तिः भवति। यदि सिद्धभावमात्रं पक्षता स्यात् तदा अत्र अनुमितेः प्राक्काले सिद्धेः वर्तमानत्वात् सिद्धभावरूपा पक्षता नास्ति। पक्षता अभावात् तत्र अनुमितेः उत्पत्तिः अपि न स्यात्। भवति च अनुमिति उत्पत्तिः, अतः अत्र व्यभिचारः स्यात्। कारणीभूता पक्षता नास्ति सिद्धभावरूपा, अनुमितिश्च जायते, अतः व्यतिरेकव्यभिचारः। अतः अनुमितेः प्राक्काले पक्षता संपत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं देयम्। कृते च विशेषणोपादाने सिसाधैषा विरह विशिष्ट सिद्धभाव रूपा पक्षता समागता। कुतः? तत्र विशेषणाभाव प्रयुक्त विशिष्टा भाव रूपा पक्षता। यतोहि सिसाधैषा विरह विशिष्टा सिद्धिः प्रतिबंधिका भवति। तत्र यत्र सिद्धिः अपि अस्ति सिसाधैषा अपि अस्ति, तत्र सिसा विशिष्ट घटकीभूतं विशेषणं सिसाधैषा विरह रूपं तत्तु इदानीं नास्ति। अतः विशेषणाभाव प्रयुक्त विशिष्टा भाव रूपा पक्षता तत्र समागता। अतः सिसाधैषा विरह विशिष्ट सिद्ध भावः पक्षता इति पक्षतायाः लक्षणं स्वीकर्तव्यम्। अत्र प्राचीनाः एवं वदन्ति, मुमुक्षोः श्रुतिशब्दात् आत्मनि इतरभेद निश्चयो जायते। यद्यपि मुमुक्षोः श्रुतिशब्दात् वेदवाक्यात् आत्मनः इतरभेद निश्चयो भवति, तथापि इतरभेदवत्तया आत्मनः मननं मे जायतां यदि एतादृशी इच्छा भवति चेत् आत्मा इतरभिन्नः इत्याकारिका अनुमितिः पौनः पुण्येन भवति। यतः आत्मा इतरभिन्नः इत्याकारिका अनुमितिः पौनः पुण्येन भवति, इच्छा सत्येव इयम् अनुमितिः पौनः पुण्येन भवति। अतः सिसाधैषा मात्रम् एव पक्षता इति प्राचीनानाम् आक्षेपः। तत्रैव अन्ये प्राचीनाः एवं वदन्ति, यत्र साध्यनिश्चयसत्त्वे बाधनिश्चयसत्त्वे वा अनुमितेः उत्पत्तिः न भवति। बाधनिश्चयो नाम साध्याभावनिश्चयः। साध्यनिश्चयसत्त्वे अनुमितिः निष्प्रयोजना सती नोत्पद्यते। साध्याभावनिश्चयसत्त्वे प्रतिबंधक सद्भावात् अनुमितेः उत्पत्तिः न भवति। परन्तु यथा साध्यनिश्चयसत्त्वे साध्याभावनिश्चयसत्त्वे वा अनुमितेः उत्पत्तिः न भवति, तथैव साध्यनिश्चयसत्त्वे साध्याभावनिश्चयसत्त्वे वा साध्यसंशयोऽपि नोत्पद्यते। एवञ्च यत्र साध्यनिश्चयाभावः भवति तत्र साध्यसंशयो भवति, अथवा यत्र साध्याभावनिश्चयाभावो भवति तत्रापि साध्यसंशयो भवति। एवं यत्र साध्यसंशयो भवति तत्र अनुमित्युत्पत्तिः भवति, यत्र च साध्यसंशयाभावः भवति तत्र अनुमित्युत्पत्तेरभावः इति अन्वयव्यतिरेकाभ्याम् अनुमितिं प्रति साध्यसंशयस्य कारणत्वमपि आगतम्। तथा च सिसाधैषा विरह विशिष्ट सिद्धभावः यत्र भवति तत्र साध्यसंशयः भवत्येव। तथा च अनुमितिं प्रति सिसाधैषा विरह विशिष्ट सिद्धभाव रूप पक्षता कल्पनापेक्षया साध्यसंशयस्यैव पक्षतात्वं स्वीकर्तव्यम्। अतः
साध्य संशय एव पक्षता इति अन्ये प्राचीनाः वदन्ति। तन्मत खण्डनाय अत्र उच्यते यदि साध्य संशयः पक्षता स्यात् अथवा सिसाधैषा मात्रं यदि पक्षता स्यात् तदा गगनं मेघवत् घनगर्जनवत्वात् इत्यत्र मेघव्याप्य घनगर्जनवत् गगनम् इति परामर्शो भवति। तस्मात् परामर्शात् गगनं मेघवत् इति अनुमितिः भवति। यदि सिसाधैषा मात्रं पक्षता स्यात् अर्थात् तदा गृहाभ्यन्तरस्थ पुरुषस्य गगने मेघानुमितिर्जायताम् इत्याकारिका इच्छा नास्ति अथवा गगनं मेघवन्नमा इत्याकारक संशयोपि गृहाभ्यन्तरस्थ पुरुषस्य नास्ति। तस्मात् यदि सिसाधैषा मात्रं पक्षता स्यात् तर्हि सिसाधैषायाः अभावात् अत्र पक्षता न स्यात्। पक्षता भावादपि यदि अनुमिति उत्पत्तिः भवति चेत् व्यतिरेकव्यभिचारः, कारणाभावात् कार्यसत्वरूप व्यतिरेकव्यभिचारापत्तिः। अतएव साध्य संशयो न पक्षता न वा सिसाधैषा मात्रं पक्षता अपितु सिसाधैषा विरह विशिष्ट सिद्ध भाव एव पक्षता। इदमेव तत्र मूले लिखितमस्ति सिसाधैषा मात्रं न पक्षता विनापि सिसाधैषां घनगर्जितेन मेघानुमानात्। अतएव नाम व्यतिरेक व्यभिचारादेव साध्य संदेहोपि न पक्षता विनापि साध्य संदेहं तदनुमानात् अर्थात् मेघानुमितेः। अत्र पक्षतायाः लक्षणम् उच्यते सिसाधैषा विरह विशिष्ट सिद्ध भावः पक्षता। अत्र मूले सिद्धौ सिसाधैषा विरह विशिष्टत्व विशेषणस्य प्रयोजनम् उच्यते। यत्र सिद्धिः अस्ति सिसाधैषापि अस्ति अर्थात् पर्वतो वह्निमान् इति सिद्धिः अस्ति। तत्र पर्वते वह्निनिमितिर्मे जायताम् इत्याकारिका इच्छापि अस्ति। तत्र तदुत्तरक्षणे अनुमितेः उत्पत्तिः भवति। अतः अनुमितेः प्राक् काले पक्षता अपेक्षिता वर्तते। यदि सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं न स्यात् तदा अनुमितेः प्राक् काले सिद्धेः वर्तमानत्वेन सिद्धभावरूपा पक्षता तत्र नागता। पक्षतायाः अभावात् तत्र अनुमित्युत्पत्तेः अपि न स्यात्। अतः भवति च तत्र अनुमितिः। एतदर्थम् अनुमितेः प्राक् काले पक्षता सम्पत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं देयम्। कृते च सिसाधैषा विरह विशिष्टत्व विशेषणोपादाने सिसाधैषा विरह विशिष्ट सिद्ध भाव रूपा पक्षता तत्र समागता। कुतः तत्र विशिष्टमस्ति सिसाधैषा विरह विशिष्ट सिद्धेति। तत्र विशिष्ट घटकी भूतस्य विशेष्यस्य सिसाधैषा सिद्धिरूपस्य वर्तमानत्वेपि सिसाधैषायाः सत्वात् सिसाधैषा विरह रूपं विशेषणं तत्र नास्ति। विशेषणाभावात् तत्र विशेषण विशिष्ट विशेष्यस्यापि अभावो भवति। अतः अत्र विशिष्ट सिद्ध भाव रूपा पक्षता आगता। तस्मात् तदनन्तर क्षणे अनुमितिः भवति। कोऽयं विशिष्टाभावः तत्र उच्यते। अतएव तत्र मूले लिखितमस्ति तथा च यत्र सिद्धौ सत्यामपि सिसाधैषा सत्वे अनुमितिः भवत्येव। अतः सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं देयम् इति तु मूले अस्ति। परन्तु अत्र यम् आशंका भवति यत्र सिद्धिः अस्ति तत्रापि सिद्धभावरूपा पक्षता कथम् आगता। तत्र उच्यते
अयं विशिष्टाभावः एकः अभावो अस्ति विशिष्टाभावः। विशिष्टाभावो नाम परस्परं विशेष्य विशेषणभावापन्नयोः मध्ये अन्यतरस्य अभावे उभयोः अभावे वा यत्र उभयाभावः वर्तते तत्र यः अभावो भवति स अभावः विशिष्टाभावः इति उच्यते। अयं च विशिष्टाभावः त्रिविधो भवति। विशेषणाभाव प्रयुक्त विशिष्टाभावः, विशेष्याभाव प्रयुक्त विशिष्टाभावः, उभयाभाव प्रयुक्त विशिष्टाभावश्च। विशेषणाभाव प्रयुक्त विशिष्टाभावो नाम यत्र विशिष्ट घटकं विशेषणं नास्ति परं विशिष्ट घटकं विशेष्यं वर्तते तत्र यः विशिष्टाभावो भवति स विशिष्टाभावः विशेषणाभाव प्रयुक्त विशिष्टाभावः। यथा यत्र सिद्धिः अस्ति सिसाधैसापि अस्ति तत्र विशेषणाभाव प्रयुक्त विशिष्टाभावरूपा पक्षता भविष्यति। कुतः अत्र विशिष्टमस्ति सिसाधैसा विरह विशिष्टा सिद्धेति। अत्र विशिष्ट घटकं विशेषणं वर्तते सिसाधैषा विरह इति। यदि तत्र सिसाधैसा अस्ति सिद्धिः अपि अस्ति तत्र विशिष्ट घटकीभूतं सिसाधैषा विरह रूपं विशेषणं नास्ति। तस्मात् यः विशिष्टाभावो भवति सः विशिष्टाभावः विशेषणाभाव प्रयुक्त विशिष्टाभावः। अर्थात् यत्र सिद्धिः अस्ति सिसाधैषा अपि अस्ति तत्रापि सिसाधैषा विरह विशिष्ट सिद्धेः अभावो भवितुमर्हति। अयमेव विशिष्टाभावः विशेषणाभाव प्रयुक्त विशिष्टाभावः। यत्र च विशिष्ट घटकं विशेषणं वर्तते परं विशिष्ट घटकं विशेषणं नास्ति, विशिष्ट घटकं विशेषणम् अस्ति परन्तु विशिष्ट घटकं विशेष्यं यत्र नास्ति तत्र यः विशिष्टाभावः भवति सः विशेष्याभाव प्रयुक्त विशिष्टाभावः। यथा यत्र बह्निव्याप्य धूमवान् अयं पर्वतो बह्निमान् इत्यादि सिद्ध्यात् पर्वतो बह्निमान् पर्वतः बह्निमान् इति सिद्धिः अस्ति। एवं स्वीकर्तव्यं यत्र पर्वतः बह्निमान् इति सिद्धिः नास्ति अथ च पर्वते बह्ननमितिर्मे जायतामित्याकारिका सिसाधैषापि नास्ति तत्र यः विशिष्टाभावो भवति स विशिष्टाभावः विशेष्याभाव प्रयुक्त विशिष्टाभावः। यथा अत्र विशिष्टमस्ति सिसाधैषा विरह विशिष्टा सिद्धेति। तत्र विशिष्ट घटकं विशेषणं वर्तते सिसाधैषा विरह इति। अत्र सिसाधैषा नास्ति अतः सिसाधैषा विरह रूपं विशेषणं वर्तते। सिद्धिः परं नास्ति विशेष्यम् अतः विशेष्यस्य अभावात् अत्र यः विशिष्टाभावो भवति स विशिष्टाभावः विशेष्याभाव प्रयुक्त विशिष्टाभावः। एवमेव यत्र विशिष्ट घटकं विशेषणं नास्ति विशेष्यमपि नास्ति तत्र यः विशिष्टाभावो भवति स च भावः उभयाभाव प्रयुक्त विशिष्टाभावः। यथा यत्र सिद्धिः अस्ति यत्र सिद्धिः नास्ति सिसाधैषा च वर्तते तत्र सिसाधैषा विरह विशिष्ट सिद्धभावो भवति। अयं च भावः अयं च विशिष्टाभावः उभयाभाव प्रयुक्त विशिष्टाभावः। यतोहि अत्र विशिष्टमस्ति सिसाधैषा विरह विशिष्टा सिद्धेति। विशिष्ट घटकं विशेषणं सिसाधैषा विरह रूपं। यतः अत्र सिसाधैषा अस्ति अतः सिसाधैषा विरह रूपं विशेषणं नास्ति। सिद्धिः अपि नास्ति अतः उभयाभाव प्रयुक्त विशिष्टाभावो अत्र अस्ति इति स्वीकर्तव्यम्। अतः अयं विशिष्टाभावः त्रिविधो भवति अनेन प्रकारेण। इदमेव अयमेव त्रिविधः विशिष्टाभावः क्रमेण अत्र मूले प्रतिपाद्यते। तथा च यत्र सिद्धिः नास्ति तत्र सिसाधैषायां सत्याम् असत्यामपि पक्षता। अस्य अन्वयः एवं भवति
यत्र सिद्धिः नास्ति तत्र सिसाधैसायां सत्याम् अपि पक्षता, यत्र सिद्धिः नास्ति तत्र सिसाधैसायाम् असत्यामपि पक्षता। यत्र सिद्धिः नास्ति तत्र सिसाधैसायां सत्याम् उभयाभाव प्रयुक्त विशिष्टा भाव रूपा पक्षता। यतोहि तत्र विशिष्टमस्ति सिसाधैषा विरह विशिष्टा सिद्धेति, विशिष्ट घटकं विशेषणमस्ति सिसाधैषा विरह, तत्तु सिसाधैषायाः वर्तमानत्वात् सिसाधैषा विरह रूपं विशेषणं नास्ति, सिद्धिः अपि नास्ति, विशेष्यस्यापि अभावो वर्तते। अतो अत्र यः विशिष्टाभावो भवति स विशिष्टाभावः उभयाभाव प्रयुक्त विशिष्टाभावः। यत्र च सिद्धिः नास्ति तत्र सिसाधैषायाम् असत्यां विशेष्याभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता आगता। कुतः अत्र विशिष्ट घटकं विशेषणं वर्तते सिसाधैषा विरह इति। अत्र सिसाधैषायाः अभावात् विशेषणं तु वर्तते सिसाधैषा विरह रूपं, परन्तु विशेष्यं नास्ति, सिद्धिः विशेष्य रूपा सिद्धिः नास्ति। अतो अत्र यः विशिष्टाभावो भवति स विशेष्याभाव प्रयुक्त विशिष्टाभावः। अतः विशेष्याभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता अत्र भविष्यति। एवमेव यत्र सिसाधैषा अस्ति तत्र सिद्धौ सत्याम् असत्याम् अपि पक्षता इत्येव मूले लिखितमस्ति। तस्य अन्वयः भवति यत्र सिसाधैषा अस्ति तत्र सिद्धौ सत्याम् अपि पक्षता, यत्र सिसाधैषा अस्ति तत्र सिद्धौ असत्याम् अपि पक्षता। यत्र सिद्धौ सिसाधैषा अस्ति तत्र सिद्धौ सत्यां विशेषणाभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता भविष्यति। कुतः अत्र विशिष्टमस्ति सिसाधैषा विरह विशिष्टा सिद्धेति। तत् यतः अत्र सिद्धेः अस्ति अतः विशिष्ट घटकं विशेष्यं तु वर्तते, परन्तु सिसाधैषापि अस्ति, अतः विशिष्ट घटकं विशेषणं सिसाधैषा विरह रूपं तत्तु इदानीं नास्ति। अतः विशेषणाभावात् अत्र विशिष्टाभावो भवति। एतदर्थम् अत्र पक्षता विशेषणाभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता भविष्यति। एवञ्च यत्र सिसाधैषा अस्ति तत्र सिद्धौ असत्याम् उभयाभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता भविष्यति। यतोहि अत्रापि विशिष्ट घटकं विशेषणं सिसाधैषा विरह रूपं तदपि नास्ति, यतोहि सिसाधैषा तत्र वर्तते। अत्र विशेष्यमपि सिद्धिरूपा विशेष्यमपि नास्ति। अतः अत्र यः विशिष्टाभावो भवति स विशिष्टाभावः उभयाभाव प्रयुक्त विशिष्टाभावः। इदमेव अत्र लिखितमस्ति यत्र च सिसाधैषा अस्ति तत्र सिद्धौ सत्याम् असत्याम् अपि पक्षता। अत्र पुनः शङ्का भवति यत्र सिद्धिः अस्ति तदपि तथापि सिद्धभावरूपा पक्षता भविष्यति, यदि सिद्धिः नास्ति चेत् तदापि सिद्धभावरूपा पक्षता भविष्यति चेत् कदा पक्षता न भवति मर्हति? तत्र उच्यते यत्र सिद्धिः अस्ति सिसाधैषा च नास्ति तत्र सिसाधैषा विरह विशिष्ट सिद्धेः सत्वात् सिद्धभावरूपा पक्षता न भवति, अतः तत्र अनुमितिः अपि न भवति। अतएव इदं लिखितमस्ति यत्र सिद्धिः अस्ति सिसाधैषा च नास्ति तत्र न पक्षता, सिसाधैषा विरह विशिष्ट सिद्धेः तत्र सत्वात् इति। अत्र पुनः आशंका भवति यत्र सिद्धिः अस्ति सिसाधैषा अपि अस्ति तदुत्तरक्षणे अनुमित्युत्पत्त्यर्थम् अनुमितेः प्राक्काले पक्षता सम्पत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणमस्ति, परन्तु इदं न संभवति। अत्र सिसाधैषा विरह विशिष्टत्वं विशेषणं सिद्धौ व्यर्थमेव भाति। कुतः? तत्र उच्यते अनुमितेः परामर्शः कारणं, सिद्धिः प्रतिबन्धिका, सिसाधैषा च उत्तेजिका भवति।
परन्तु एतेषां त्रयाणां सिसाधैषा सिद्धिपरामर्शाणाम् एककाले सत्त्वे एव सिसाधैषायाः उत्तेजकत्वं सम्भवति। परन्तु एतेषां त्रयाणां सिसाधैषा सिद्धिपरामर्शाणाम् एककाले सत्त्वं कथमपि न सम्भवति। कुतः? योग्यविभुविशेषगुणानां योगपद्यनिषेधात्। अर्थात् योग्याः ये विभूनां व्यापकानाम् आकाशात्मनां ये योग्यविशेषगुणाः सन्ति तेषां युगपत् उत्पत्तिः न भवति। अर्थात् एककालावच्छेदेन उत्पत्तिः न भवति, अपि तु क्रमेण एव उत्पत्तिः भवति। एवञ्च एतेषां ज्ञानादीनां दिक्क्षणावस्थायित्वमपि अस्ति। यतोहि आत्मविशेषगुणानां स्वोत्तरवर्तिगुणनाशत्वनियमात् इति। तथा च यत्र प्रथमक्षणे सिद्धिः अतः सिद्धिः सिसाधैषा परामर्शाः एते क्रमेणैव भवितुमर्हन्ति। एककालावच्छेदेन एतेषाम् उत्पत्तिः कथमपि न सम्भवति। तथा च यत्र प्रथमक्षणे सिद्धिः भवति, द्वितीयक्षणे सिसाधैषा, तृतीयक्षणे परामर्शः। तत्र परामर्शक्षणे सिद्धेः नाशात् सिद्धभावरूपा पक्षता सुतरां समागता। तदर्थं सिसाधैषा विरहविशिष्टत्वं सिद्धौ विशेषणम् आवश्यकं नास्ति। अतः सिसाधैषा विरहविशिष्टत्वं विशेषणं सिद्धौ व्यर्थमेव इति। यदि एवं स्वीक्रियते, यदि प्रथमक्षणे सिसाधैषा, द्वितीयक्षणे सिद्धिः, तृतीयक्षणे परामर्शः, तदा परामर्शक्षणे सिसाधैषायाः नाशात्, सिसाधैषायाः अभावात्, सिसाधैषा विरहविशिष्ट सिद्धेश्च सद्भावात् तत्र चतुर्थक्षणे अनुमितिः न भवति। तथा च यत्र प्रथमक्षणे सिसाधैषा, द्वितीयक्षणे सिद्धिः, तृतीयक्षणे परामर्शः, तत्र सिद्धौ सिसाधैषा विरहविशिष्टत्वं विशेषणे दत्तेपि अनुमितिरूपा इष्टसिद्धिर्न जाता। अतोपि सिसाधैषा विरहविशिष्टत्वं व्यर्थमेव। यदि प्रथमक्षणे परामर्शः, द्वितीयक्षणे सिद्धिः, तृतीयक्षणे सिसाधैषा इति एवं क्रमेण स्वीक्रियते, तदा सिद्धिक्षणे सिसाधैषा विरहविशिष्ट सिद्धभावरूपा पक्षता, विशेषणाभाव प्रयुक्त विशिष्टाभावरूपा पक्षता तु समागता। परन्तु तत्र तदनन्तरक्षणे अनुमितिः न भवति। यतोहि अनुमितिकारणीभूतस्य परामर्शस्य तत्र तृतीयक्षणे नाशात् परामर्शाभावात् अनुमितेः उत्पत्तिः न भवति। एतदर्थं सिसाधैषा विरहविशिष्टत्वं विशेषणम् अत्रापि व्यर्थमेव भाति। अतः सिद्धौ सिसाधैषा विरहविशिष्टत्वं किमर्थं विशेषणमस्ति इत्येव शङ्का भवति। इदमेव मूले लिखितम् अस्ति। ननु यत्र परामर्शानन्तरं सिद्धिः ततः सिसाधैषा, तत्र सिसाधैषा काले परामर्शनाशात् न अनुमितिः। अर्थात् यत्र प्रथमक्षणे परामर्शः, द्वितीयक्षणे सिद्धिः, तृतीयक्षणे सिसाधैषा, तत्र विशेषणाभाव प्रयुक्त विशिष्टाभावरूपा पक्षता तु अस्ति। यतोहि सिसाधैषा विरहविशिष्ट सिद्धेः अभावः पक्षता। अत्र विशिष्ट घटकीभूतं विशेषणं नास्ति, विशेष्यं परं वर्तते। अतः विशेषणाभाव प्रयुक्त विशिष्टाभावरूपा पक्षता तु अस्ति। परन्तु अनुमितिकारणीभूत परामर्शस्य अभावात् तत्र अनुमितेः उत्पत्तिः न भवति। एवं यत्र सिद्धि परामर्श सिसाधैषा क्रमेण भवन्ति, अर्थात् प्रथमक्षणे सिद्धिः, द्वितीयक्षणे परामर्शः, तृतीयक्षणे सिसाधैषा इति क्रमेण भवन्ति, तत्र सिसाधैषा काले सिद्धेः नाशात् प्रतिबंधका भावादेव अनुमितिः, प्रतिबंधका भावादेव अर्थात् प्रतिबंधका भावात् सिद्धभावरूपा पक्षता समागता। तत्र कारण परामर्शस्य सत्त्वात् सुतराम् अनुमितिः। तदर्थं सिसाधैषा विरहविशिष्टत्वं विशेषणं सिद्धौ न देयम्। यत्र च सिसाधैषा सिद्धिपरामर्शाः सन्ति,
अर्थात प्रथम क्षणे सिसाधैषा, द्वितीय क्षणे सिद्धिः, तृतीय क्षणे परामर्शः इति क्रमेण भवन्ति। तत्र परामर्शकाले सिसाधैषैव नास्ति, अथवा यत्र प्रथम क्षणे सिद्धि सिसाधैषा, द्वितीय क्षणे परामर्शः, तृतीय क्षणे सिद्धिः, तत्र सिद्धिकाले सिसाधैषायाः नासात् सिसाधैषा विरह विशिष्ट सिद्धेः सत्वात् तत्र अनुमितिः न भवति। तथा च सिसाधैषा विरह विशिष्टत्वं विशेषणं व्यर्थमेव। अत्र मध्ये एका शङ्का भवति, एतेषां त्रयाणां युगपदुत्पत्तिः कथं न भवितुमर्हति? तत्र उच्यते योग्य विभु विशेष गुणानां यौगपद्यनिषेधात्। अर्थात् योग्याः प्रत्यक्ष विषयाः ये विभूनां व्यापकानाम् आकाशात्मनां विशेषगुणाः सन्ति तेषाम् एककालावच्छेदेन उत्पत्तिः न सम्भवति। एतदर्थं क्रमेणैव एते भवन्ति। यदि क्रमेणैव भवन्ति चेत् सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं न देयमेव इत्येव अत्र आक्षेपो भवति। तदेव लिखितमस्ति, यत्र सिसाधैषा सिद्धि परामर्शाः सन्ति तत्र परामर्शकाले सिसाधैषैव नास्ति। एवं अन्यत्रापि नाम यत्र प्रथम क्षणे सिसाधैषा, द्वितीय क्षणे परामर्शः, तृतीय क्षणे सिद्धिः, तत्र सिद्धिकाले परामर्शकाले वा न सिसाधैषा योग्य विभु विशेष गुणानां यौगपद्य निषेधात् इति। तत् कथं सिसाधैषा विरह विशिष्टत्वं सिद्धिर्विशेषणम् इति चेत् इयत् पर्यन्तं शङ्का आक्षेपोऽस्ति। इति चेत् न, इत्यनेन तस्य समाधानम् अत्र समाधत्ते। तत्र यत्र बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शो नाम यस्मिन् परामर्शे घटकतया सिद्धिः अपि भासते स परामर्शः सिद्ध्यात्मक परामर्शः। यतोहि परामर्शस्य आकारो अस्ति बह्निव्याप्य धूमवान् पर्वतः इति, सिद्धेः आकारो अस्ति पर्वतो बह्निमान् इति। यस्मिन् ज्ञाने उभयोः समावेशः भवति तत् सपरामर्शः सिद्ध्यात्मक परामर्शः। तस्य आकारो भवति बह्निव्याप्य धूमवान् पर्वतः बह्निमान् इति। यत्र बह्निव्याप्य धूमवान् पर्वतः बह्निमान् इति सिद्ध्यात्मक परामर्शस्य प्रत्यक्षम्, अर्थात् प्रथम क्षणे बह्निव्याप्य धूमवान् पर्वतः बह्निमान् इति सिद्ध्यात्मक परामर्शस्य प्रत्यक्षम्, तद्द्वितीय क्षणे पर्वते बह्नन्मितिर्मे जायताम् इत्याकारिका सिसाधैषा इच्छा वर्तते, तत् तृतीय क्षणे पर्वतो बह्निमान् इति अनुमितिः भवति इति तु वस्तुस्थितिः। परन्तु यत्र प्रथम क्षणे बह्निव्याप्य धूमवान् अयं पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्श प्रत्यक्षं, तद्द्वितीय क्षणे पर्वते बह्नन्मितिर्मे जायताम् इत्याकारिका इच्छा, तत् तृतीय क्षणे अनुमित्युत्पत्त्यर्थम् अनुमितेः प्राक्काले पक्षता सम्पादनीया भवति। यदि सिद्धभावमात्रं पक्षता स्यात् तर्हि अत्र पूर्वोत्पन्न सिद्धेः सत्वात् सिद्धभावरूपा पक्षता नागता। पक्षतायाः अभावात् अनुमित्युत्पत्तेः अपि न स्यात्। भवति च अनुमित्युत्पत्तिः, एतदर्थं तत्र व्यतिरेकव्यभिचारापत्तिः स्यात्। यतोहि तत्र पक्षतारूप कारणं नास्ति, अनुमितिश्च जायते। अतः एतादृश व्यतिरेक व्यभिचारापत्ति परिहाराय सिद्धौ सिसाधैषा विरह विशिष्टत्वं विशेषणं देयम्। कृते च सिसाधैषा विरह विशेषणोपादाने सिद्धेः यत्र प्रथम क्षणे बह्निव्याप्य धूमवान् पर्वतः बह्निमान् इत्याकारक सिद्ध्यात्मक परामर्शः, तद्द्वितीय क्षणे पर्वते बह्नन्मितिर्मे जायताम् इत्याकारिका इच्छा, तस्मिन् सिसाधैषा काले
सिद्धि परामर्श सिसाधैषाणां समावेशात् सिसाधैषानंतर क्षणे अनुमित्युत्पत्त्यर्थं सिसाधैषा उत्पत्ति क्षणे पक्षता संपादनीया भवति। इदानीं सिसाधैषा विरह विशिष्टत्वं यदि सिद्धौ विशेषणमस्ति चेत् तत्र सिसाधैषा काले सिद्धेः अपि अस्ति सिसाधैषा अपि अस्ति। तर्हि सिसाधैषा विरह रूपं विशेषणं तत्र नास्ति। सिसाधैषा विरह रूप विशेषणाभावात् अत्र विशिष्टस्यापि अभावो भवति। अतो अत्र यः विशिष्टाभावः विशेषणाभाव प्रयुक्त विशिष्टाभाव रूपा पक्षता तत्र समागता। एतदर्थं सिद्धि सिसाधैषा समानकालीन सिद्धौ सिद्धिकाले पक्षता संपत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणं देयमेव। इदमेव तत्र लिखितमस्ति। इति चेत् न यत्र बह्निव्याप्य धूमवान् पर्वतः बह्निमान् इति प्रत्यक्षं स्मरणं वा ततः सिसाधैषा तत्र पक्षता संपत्तये सिसाधैषा विरह विशिष्टत्वं विशेषणं देयम्। अर्थात् तद् विशेषणस्य आवश्यकत्वात् नाम सिसाधैषा विरह सिसाधैषा विरह विशिष्टत्व विशेषणस्य आवश्यकत्वात्। अत्र मध्ये काचन आशंका अत्र मध्ये आशंका भवति। यत्र प्रथमक्षणे बह्निव्याप्य धूमवान् अयं पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शः तद् द्वितीयक्षणे पर्वते बह्निर्मितिर्मे जायतामित्याकारिका इच्छैव कथं संभवति? यतो हि इच्छां प्रति इष्ट साधनता ज्ञानं कारणं। तत्तु इदानीम् इच्छा व्यवहित प्राक् काले नास्ति। यतो हि प्रथमक्षणे अस्ति बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्श प्रत्यक्षम्। द्वितीयक्षणे सिसाधैषा पर्वते बह्निर्मितिर्मे जायताम् इत्याकारिका इच्छा। अतः अत्र इच्छा प्राक् काले इष्ट साधनता ज्ञानाभावात् इच्छायाः उत्पत्ति एव न संभवति। यदि इच्छा न भवति चेत् तत्र इच्छा काले सिसाधैषा काले पक्षता संपत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं विशेषणं व्यर्थम् एव भवति। तत्र उच्यते यत्र बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शः प्रथमक्षणे अस्ति। द्वितीयक्षणे पर्वते बह्निर्मितिर्मे जायताम् इत्याकारिका सिसाधैषा। तत्र सिसाधैषा प्राक् काले इष्ट साधनता ज्ञानमपि स्वीकर्तव्यम्। प्राक् काले कदा इष्ट साधनता ज्ञानं कस्मिन् क्षणे इष्ट साधनता ज्ञानं स्वीकर्तव्यं? तत्र उच्यते परामर्शात् परामर्श प्रत्यक्षात् प्रागेव इष्ट साधनता ज्ञानं स्वीक्रियते। तत्र उच्यते यदि प्रथमक्षणे इष्ट साधनता ज्ञानम् अनुमितिः मदिष्ट साधनम् इत्याकारक इष्ट साधनता ज्ञानं यदि प्रथमक्षणे अस्ति, द्वितीयक्षणे बह्निव्याप्य धूमवान् पर्वतो बह्निमान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्श प्रत्यक्षम्, तृतीयक्षणे पर्वते बह्निर्मितिर्मे जायताम् इत्याकारिका इच्छा ततो अनुमितिः इति कल्पयामश्चेत् द्वितीयक्षणे पक्षता परामर्श प्रत्यक्षमेव न संभवति। कुतः? इच्छा सामग्री सर्वतो बलीयसी भवति। यदि प्रथमक्षणे अनुमितिः मदिष्ट साधनम् इत्याकारक इष्ट साधनता ज्ञानं भवति चेत् तद् द्वितीयक्षणे बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इत्याकारक परामर्शस्य प्रत्यक्षमेव न संभवति। अतः परामर्श प्राक् काले इष्ट साधनता ज्ञानं न स्वीकर्तव्यम्। यदि परामर्शात् व्यवहितोत्तर काले इष्ट साधनता ज्ञानं यदि स्वीक्रियते तदा क्रमो भविष्यति। प्रथमक्षणे बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इत्याकारक परामर्श प्रत्यक्षम्, द्वितीयक्षणे अनुमितिः मदिष्ट साधनम् इत्याकारक इष्ट साधनता ज्ञानं, तदा तृतीयक्षणे पर्वते बह्निर्मितिर्मे जायताम् इत्याकारिका सिसाधैषा ततोनुमितिः। तत्र सिसाधैषा काले परामर्शस्य नाशात् तत्र तदनंतर क्षणे अनुमित्युत्पत्तिः एव भवितुं नार्हति। एतदर्थं
परामर्शा व्यवहितोत्तर क्षणेपि इष्ट साधनता ज्ञानं न स्वीकर्तव्यम्। अतः यस्मिन् क्षणे परामर्शस्य प्रत्यक्षं तस्मिन्नेव क्षणे इष्ट साधनता ज्ञानमपि स्वीकर्तव्यम्। तर्हि उच्यते एकस्मिन् क्षणे ज्ञानद्वयस्य उत्पत्तिः कथं सम्भवति? ज्ञानद्वयं कथं सम्भवति? तत्र उच्यते अदम् एकमेव ज्ञानं भविष्यति समूहालम्बनात्मकं ज्ञानं। समूहालम्बनात्मकं ज्ञानं नाम नानामुख्यविशिष्टताशाली ज्ञानं समूहालम्बनं भवति। अतः समूहालम्बनं ज्ञानं समूहालम्बनं परामर्शप्रत्यक्षं तत्र भवति। तस्य आकारो भविष्यति वह्निव्याप्य धूमवान् पर्वतो बह्निमान् अनुमितिश्च मदिष्ट साधनम् एतादृशम्। अत्र एतादृशं परामर्शस्य प्रत्यक्षं भविष्यति वह्निव्याप्य धूमवान् पर्वतो बह्निमान् अनुमितिश्च मदिष्ट साधनम् इति। अत्र प्रथमक्षणे इच्छा सामग्री अपि अस्ति, अनुमिति सामग्री अपि अस्ति। अतः द्वितीयक्षणे इच्छायाः उत्पत्तिः भवितुमर्हति। तथा च यत्र प्रथमक्षणे वह्निव्याप्य धूमवान् पर्वतो बह्निमान् अनुमितिश्च मदिष्ट साधनम् इत्याकारक परामर्शस्य प्रत्यक्षं तद् द्वितीयक्षणे पर्वते बह्निर्निमितिर्मे जायताम् इत्याकारिका इच्छा तत् तृतीयक्षणे अनुमित्युत्पत्त्यर्थं सिसाधैषा विरह विशिष्टत्वं विशेषणं देयम्। अत्र उच्यते अत्र परामर्शस्य स्वरूपमस्ति सिसाद् वह्निव्याप्य धूमवान् पर्वतो बह्निमान् अनुमितिश्च मदिष्ट साधनम् इति। अत्र एतादृशस्य परामर्शस्य अनुमिति इष्ट साधनता विषयकत्वं कथमपि न सम्भवति। कुतः? स्वायोग्य मुख्य विशेषक ज्ञाने चक्षुरादेः असामर्थ्यात्। यतोहि अत्र स्वायोग्य मुख्य चक्षुषः अयोग्य मुख्य विशेषकं ज्ञानमस्ति अनुमितिः मदिष्ट साधनम्। अत्र एतादृश इष्ट साधनता ज्ञाने चक्षुरादेः सामर्थ्यं नास्ति। अतः वह्निव्याप्य धूमवान् पर्वतो बह्निमान् अनुमितिश्च मदिष्ट साधनम् इत्याकारक परामर्शस्य प्रत्यक्षं कथमपि न सम्भवति। एतदर्थं प्रत्यक्षं विहाय स्मरणम् इति मूले उक्तम्। अतएव तत्र मूले लिखितमस्ति यत्र वह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति प्रत्यक्षं स्मरणं वा। ततः सिसाधैषा तत्र पक्षता संपत्तये तद विशेषणम् अर्थात सिसाधैषा विरह विशिष्टत्व विशेषणं देयम्। अत्र अनुमितौ परामर्शः कारणं भवति, सिसाधैषा उत्तेजिका भवति, सिद्धेः प्रतिबन्धिका भवति। परन्तु सिसाधैषा केन रूपेण उत्तेजिका? यतोहि सिसाधैषा नाम साधयितुम् इच्छा। इच्छात्वेन उत्तेजिका भवति, अनुमितित्व प्रकारक इच्छात्वेन उत्तेजिका भवति, तत्तद् व्यक्तित्वेन वा उत्तेजिका भवति। अत्र इदम् उच्यते यदि इच्छायाः इच्छात्वेन उत्तेजकत्वं स्वीक्रियते तर्हि को दोषः? अत्र उच्यते यदि इच्छायाः इच्छात्वेन उत्तेजकत्वं स्वीक्रियते चेत् यत्र वह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शः, तदनन्तरक्षणे यत्किञ्चित् ज्ञानं मे जायताम् इत्याकारिका इच्छा, तदुत्तरक्षणे अनुमितिः न भवति इति तु वस्तुस्थितिः। परन्तु यदि यत्किञ्चित् ज्ञानं मे जायताम्, यदि इच्छात्वेन इच्छायाः उत्तेजकत्वं स्वीक्रियते तर्हि यत्किञ्चित् ज्ञानं मे जायताम् इत्याकारिकाया इच्छाया अपि उत्तेजकत्वं भविष्यति। तथा च यत्र प्रथमक्षणे वह्निव्याप्य धूमवान् अयं पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शः, तद्द्वितीयक्षणे यत्किञ्चित् ज्ञानं मे जायताम् इत्याकारिका इच्छा, तत् तृतीयक्षणे अनुमित्युत्पत्त्यापत्तिः स्यात्। न भवति च तत्र अनुमितिः। एतदर्थम् इच्छात्वेन इच्छायाः उत्तेजकत्वं न स्वीकर्तुं शक्यते।
तत्र उच्यते इच्छात्वेन यदि इच्छायाः उत्तेजकत्वं नास्ति चेत् मास्तु, परन्तु अनुमितित्वप्रकारक इच्छात्वेन इच्छायाः उत्तेजकत्वं स्वीकर्तव्यम्। तत्र उच्यते यदि अनुमितित्वप्रकारक इच्छात्वेन इच्छायाः उत्तेजकत्वं स्वीक्रियते तदा यत्र प्रथमक्षणे बह्निव्याप्य धूमवान् अयं पर्वतो बह्निमान् इति सिद्ध्यात्मकपरामर्शः, तद् द्वितीयक्षणे पर्वते प्रत्यक्षातिरिक्तं ज्ञानं मे जायताम् इत्याकारक शिशाधीशा, तत् तृतीयक्षणे पर्वतो बह्निमान् इति अनुमितिः भवति। यदि अत्र अनुमितित्वप्रकारक इच्छात्वेनैव इच्छायाः उत्तेजकत्वं स्वीक्रियते तदा यत्र प्रथमक्षणे बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मकपरामर्शः, तद्द्वितीयक्षणे प्रत्यक्षातिरिक्तं ज्ञानं मे जायताम् इत्याकारिका या इच्छा, सा इच्छा उत्तेजिका भवितुं नार्हति। यतोहि इयम् इच्छा प्रत्यक्षातिरिक्तत्वप्रकारिका ज्ञानत्वप्रकारिका वर्तते, अनुमितित्वप्रकारिका इच्छा इयं नास्ति। अतः अस्याः इच्छायाः उत्तेजकत्वानुपपत्तिः स्यात्। अतः अनुमितित्वप्रकारक इच्छात्वेनापि इच्छायाः उत्तेजकत्वं न स्वीकर्तुं शक्यते। तथा च केन रूपेण उत्तेजकत्वं स्वीकर्तव्यं? तत्र उच्यते तत्तद् व्यक्तित्वेनैव इच्छायाः उत्तेजकत्वं स्वीकर्तव्यम्। तत्तद् व्यक्तित्वेन इच्छायाः उत्तेजकत्वस्वीकारे पक्षतायाः स्वरूपं कीदृशं भविष्यति? तत्र मूले लिखितमस्ति, अत्र इदं बोध्यम् यादृश्यादृश्यसाधैषा सत्त्वे सिद्धिसत्त्वे यल्लिङ्गकानुमितिः तादृशादृश्यसाधैषा विरह विशिष्ट सिद्ध्यभावः तल्लिङ्गकानुमितौ पक्षता। यल्लिङ्गकानुमितिर्नाम यत् लिङ्गक परामर्शाभ्यवहितोत्तरा जायमानानुमितिः। यथा यत्र पर्वते बह्नन्मितिर्मे जायताम् इत्याकारिका इच्छा अस्ति, तत्र पर्वतो बह्निमान् इति सिद्धिः अपि अस्ति, तदा तदुत्तरक्षणे पर्वतो बह्निमान् इति अनुमितिः भवति। अतः एतादृशी इच्छा एव उत्तेजिका भवति। अर्थात् पर्वते बह्नन्मितिर्मे जायताम् इत्याध्यात्मिका या इच्छा, तादृश इच्छा विरह विशिष्ट पर्वतो बह्निमान् इति सिद्धभावरूपा पक्षता स्वीकर्तव्या। अर्थात् यादृश्यसाधैषा सत्त्वे प्रकृते पर्वते बह्नन्मितिर्मे जायताम् इत्याकारक इच्छा सत्त्वे बह्न विशिष्ट पर्वत विषयकानुमितिर्मे जायताम् इत्याकारक इच्छा सत्त्वे सिद्धि सत्त्वे पर्वतो बह्निमान् इति सिद्धि सत्त्वे यल्लिङ्गकानुमितिः धूमलिङ्गकानुमितिः अर्थात् धूमलिङ्गक परामर्शाभ्यवहितोत्तरानुमितिः भवति। अतः तादृश विरह विशिष्ट अर्थात् पर्वते बह्नन्मितिर्मे जायताम् इत्याकारक इच्छा विरह विशिष्टा, बह्न विशिष्ट पर्वत विषयकानुमितिर्मे जायताम् इत्याकारक इच्छा विरह विशिष्टा या सिद्धि साधु प्रतिबंधिका, तस्याः सिद्धेः अभावो तत्र पक्षता। तल्लिङ्गकानुमितौ अर्थात् धूमलिङ्गकानुमितौ तत्र पक्षता। अत्र इदमेव तत्र मूले लिखितमस्ति, क्रमेणैव लिखितमस्ति। तेन अर्थात् तत्तद् व्यक्तित्वेन इच्छायाः उत्तेजकत्वेन सिद्धि परामर्श सत्त्वेपि अर्थात् सिद्ध्यात्मक परामर्श सत्त्वेपि यत्किंचित् ज्ञानं जायताम् इति इच्छायामपि नानुमितिः। बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति प्रत्यक्ष सत्त्वेपि यत्र प्रत्यक्षातिरिक्तं ज्ञानं जायताम् इति इच्छायां सत्यां तु अनुमितिः भवत्येव। अत्र एवं चिन्तयामः, अत्र सर्वासाम् इच्छानां तत्तद् व्यक्तित्वेन प्रवेशो नास्ति। यतोहि अनुमितौ उत्तेजकी भूता इच्छा सिसाधैषा द्विविधा भवति।
एका अनुगता अननुगता अपरा अननुगता च। अनुगता इच्छा यथा पर्वते बन्धनमितिर्मे जायतां पर्वते बह्निम् अनुमिनीयाम् अथवा बन्य विशिष्ट पर्वत विषयकान् मितिर्मे जायताम् इत्यादयः याः इच्छाः सन्ति ते अनुगते इच्छा। एतासाम् इच्छानां पर्वतोद्देश्यक बन्य विधेयका निमित्त प्रकार इच्छात्वेन अनुगमो संभवः। अपरा इच्छा अस्ति अननुगत इच्छा। अपरा इच्छा वर्तते अननुगत इच्छा। यथा प्रत्यक्षातिरिक्तं ज्ञानं मे जायताम् एतत् क्षणानन्तर क्षणे अनुमितिर्मे जायताम् अथवा अनुमितिर्मे जायताम् इत्याकारिका या इच्छा भवति सा इच्छा अननुगत इच्छा। अत्र या इच्छा अननुगत इच्छा वर्तते तस्याः एव तासामेव तत्तद् व्यक्तित्वेन प्रवेशः वर्तते। अनुगत इच्छानां तु तत्तद् व्यक्तित्वेन प्रवेशो नास्ति। अतः तत्र मूले एवमेव लिखितमस्ति। अत्र पक्षता कृक्षौ तल्लिङ्गकत्वस्यापि प्रवेशो वर्तते। अर्थात् यादृश्यादृश्यसाधिसासत्वे सिद्धिसत्वे यल्लिङ्गकानुमितिः तादृश विशिष्ट सिद्धभावः तल्लिङ्गकानुमितौ पक्षता। तत्र उच्यते यत्र बह्निव्याप्य धूमवान् पर्वतो बह्निमान् इति सिद्ध्यात्मक परामर्शः तद्द्वितीय क्षणे आलोकेन पर्वते बन्धनमितिर्मे जायताम् इत्याकारिका इच्छा भवति। तत् तृतीय क्षणे पर्वतो बह्निमान् इति अनुमितिः न भवति। अतः एतादृशावस्थायां पक्षता कुक्षौ तल्लिङ्गकत्व प्रवेशेन पर्वते आलोकेन बह्निम् अनुमिनीयाम् इत्याकारिका इच्छा उत्तेजिका न भवति। अपि तु तत्तद् व्यक्तित्वेन पर्वते बन्धनमितिर्मे जायताम् धूमेन पर्वते बन्धनमितिर्मे जायताम् इत्याकारिका इच्छैव उत्तेजिका भविष्यति। अतएव तत्र मूले लिखितमस्ति एवं धूम परामर्श सत्वे अर्थात बन्यव्याप्य धूमवान् पर्वतः बन्यमान् इति सिद्ध्यात्मक परामर्श सत्वे आलोकेन बन्निम् अनुमिनीयाम् इत्याकारक इच्छायामपि अनुमितिः न भवति। यतोहि एतादृशी आलोकेन बन्निम् अनुमिनीयाम् इत्याकारिका इच्छा उत्तेजिकैव नास्ति। अत्र पुनः विचार्यते यथा पक्षता घटकी भूता सिसाधीशा तत्तद् व्यक्तित्वेन उत्तेजिका भवति तथैव सिद्धिः अपि तत्तद् व्यक्तित्वेनैव प्रतिबन्धिका भविष्यति। यतोहि सिद्धिर्नाम साध्यवत्ता निश्चयः। अर्थात् यत्र बन्निव्याप्य धूमवान् पर्वतः इति परामर्शो अस्ति तदनन्तर क्षणे यदि पर्वतो बह्निमान् इति सिद्धिः अस्ति चेत् तद् द्वितीय क्षणे अनुमितिः न भवति। अर्थात् पर्वतो बह्निमान् इत्याकारक अनुमिति विशेषं प्रति पर्वतो बह्निमान् इति सिद्धि विशेषैव प्रतिबन्धिका भवति। तस्य आकारो अयं भविष्यति। अतः तयोर्मध्ये प्रतिबद्ध प्रतिबन्धक भावः सिद्ध्यनुमित्तयोः मध्ये प्रतिबद्ध प्रतिबन्धक भावो भवति। तस्य आकारः भविष्यति पर्वतत्वावच्छिन्नोद्देश्यता निरूपित बह्नित्वावच्छिन्न विधेयता साल्यनिमित्तित्वावच्छिन्नं प्रति पर्वतत्वावच्छिन्न विशेष्यता निरूपित बह्नित्वावच्छिन्न प्रकारता सालिनिश्चयः प्रतिबन्धकः। अत्र कोटिद्वयं वर्तते प्रतिबद्ध कोटि प्रतिबन्धक कोटि च। प्रतिबद्ध कोटि अस्ति पर्वतो बह्निमान् इति अनुमितिः कोटि। तस्य आकारः अस्ति तस्य स्वरूपमस्ति पर्वतत्वावच्छिन्नोद्देश्यता निरूपित बह्नित्वावच्छिन्न विधेयता साल्यनुमितिः। अपरा कोटि अस्ति प्रतिबन्धक कोटि अर्थात् पर्वतो बह्निमान् इति सिद्धिकोटि। तस्य स्वरूपमस्ति
पर्वतत्वावच्छिन्न विशेष्यता निरूपित बन्धित्वावच्छिन्न प्रकारताशाली निश्चयः। अत्र प्रतिबद्धतावच्छेदक कोटौ प्रतिबंधकतावच्छेदक कोटौ च धर्मितावच्छेदक प्रकारतावच्छेदकौ निवेशनीयौ। यदि प्रतिबंधक कोटौ अर्थात सिद्धि कोटौ प्रकारतावच्छेदकत्वस्य प्रवेशो न स्यात् तर्हि प्रतिबद्ध प्रतिबंधकाभावस्य प्रतिबद्ध प्रतिबंधक स्वरूपस्य प्रतिबद्ध प्रतिबंधक भावस्य स्वरूपं भविष्यति पर्वतत्वावच्छिन्नोद्देश्यता निरूपित बन्धित्वावच्छिन्न विधेयता शाल्यनिमित्तत्वावच्छिन्नं प्रति पर्वतत्वावच्छिन्न विशेष्यता निरूपित बन्धि प्रकारताशाले बुद्धेः प्रतिबंधिका निश्चयः प्रतिबंधकः इति प्रतिबद्ध प्रतिबंधक भावस्य स्वरूपम् अस्ति। तत्र उच्यते यत्र बन्धिव्याप्य धूमवान् पर्वतस्तेजस्वी इत्याकारक सिद्ध्यात्मक परामर्शः। अथवा यत्र पर्वतो बन्धिव्याप्य धूमवान् पर्वतः इति परामर्शः अस्ति प्रथमक्षणे, द्वितीयक्षणे पर्वतः तेजस्वी इत्याकारक तेजस्त्वावच्छिन्न बन्यनिष्ठ प्रकारता निरूपित पर्वतत्वावच्छिन्न विशेषताशाली निश्चयः वर्तते। तत्र यदि सिसाधैषा विरह काले तत्र तदुत्तरक्षणे अनुमितिः भवति इति तु वस्तुस्थितिः। यदि सिद्धिः प्रतिबंधिका तदा अत्र पर्वतत्वावच्छिन्न विशेष्यता निरूपित बन्धित्वा तेजस्त्वावच्छिन्न बन्यनिष्ठ प्रकारताशाली निश्चयस्तु अस्त्येव। यतोहि पर्वतस्तेजस्वी इत्याकारक निश्चयः वर्तते। तत्र तदुत्तरक्षणे अनुमित्युत्पत्तिः न स्यात्। भवति च अनुमित्युत्पत्तिः एतदर्थं प्रतिबंधक कोटौ प्रकारतावच्छेदक प्रतिबंधक कोटौ प्रकारतावच्छेदकत्वम् अवश्यं निवेशनीयम्। कृते च तत्र प्रकारतावच्छेदकत्व प्रवेशे पर्वतत्वावच्छिन्नोद्देश्यता निरूपित बन्धत्वावच्छिन्न विधेयता शाल्यनिमित्तत्वावच्छिन्नं प्रति पर्वतत्वावच्छिन्न विशेष्यता निरूपित बन्धत्वावच्छिन्न प्रकारताशाली निश्चयस्यैव प्रतिबंधकत्वं स्वीकर्तव्यम्। अत्र पर्वतत्वावच्छिन्नोद्देश्यता निरूपित बन्धत्वावच्छिन्न विधेयताशाली अनुमितिः अस्ति पर्वतो बन्धिमान् इति। परन्तु सिद्धि पर्वतत्वावच्छिन्न विशेष्यता निरूपित तेजस्त्वावच्छिन्न प्रकारताशाली सिद्धि वर्तते। बन्धत्वावच्छिन्न प्रकारताशाली निश्चयो नास्ति। एतदर्थम् इयं सिद्धिः अनुमितिं प्रति प्रतिबन्धिका न भवितुमर्हति। यदि प्रतिबन्धक कोटौ धर्मितावच्छेदकत्वस्य प्रवेशो न स्यात् तदा प्रथमक्षणे बन्धिव्याप्य धूमवान् पर्वतः इति परामर्शो अस्ति। द्वितीयक्षणे पाषाणमयो अग्निमान् इति निश्चयः वर्तते। तत्र तदुत्तरक्षणे अनुमितिः भवति। यतोहि एतादृशी सिद्धि पाषाणमयो अग्निमान् इति सिद्धि पर्वतो बन्धिमान् इत्याकारक अनुमितिं प्रति प्रतिबन्धिका न भवति। यदि धर्मितावच्छेदकत्वस्य प्रवेशः प्रतिबन्धक कोटौ न स्यात् तर्हि अत्रापि पाषाणमयत्वावच्छिन्न पर्वतनिष्ठ विशेष्यता निरूपित बन्धत्वावच्छिन्न प्रकारताशाली निश्चयस्तु अस्त्येव। अतः अत्रापि पाषाणमयो अग्निमान् इत्याकारक सिद्धेः अव्यवहितोत्तर काले अनुमित्युत्पत्तिः न स्यात्। भवति च अनुमित्युत्पत्तिः एतदर्थम् एतादृशी सिद्धिः अपि प्रतिबन्धिका न भवति। एतदर्थं तत्र प्रतिबन्धकतावच्छेदक कोटौ धर्मितावच्छेदकत्वस्य प्रवेशः कर्तव्यः। कृते च प्रवेशे पर्वतत्वावच्छिन्न विशेष्यता निरूपित बन्धत्वावच्छिन्न प्रकारताशाली निश्चयस्यैव प्रतिबन्धकत्वं स्वीकर्तव्यम्। प्रकृते पाषाणमयत्वावच्छिन्न पर्वतनिष्ठ विशेष्यता निरूपित बन्धत्वावच्छिन्न प्रकारताशाली निश्चयः वर्तते। एतदर्थं पाषाणमयो अग्निमान् इत्याकारिका सिद्धिः प्रकृते प्रतिबन्धिका न भवति। इदमेव तत्र मूले लिखितमस्ति। सिसाधैषा विरह काले
यादृश सिद्धि सत्वे नानुमितिः तादृश सिद्धि विशिष्यैव तत्तद् अनुमितौ प्रतिबंधिका वक्तव्या। तेन अर्थात प्रतिबंधकतावच्छेदक कोटौ प्रकारतावच्छेदकत्व प्रवेशेण पर्वतस्तेजस्वी एवंच पाषाणमयो अग्निमान् प्रतिबंधकतावच्छेदक कोटौ धर्मितावच्छेदकत्वस्य प्रवेशेण पाषाणमयो अग्निमान् इति ज्ञानसत्त्वेपि अनुमितेः न विरोधः। तस्य अन्वयः एवं करणीयं। तेन पर्वतस्तेजस्वी इति ज्ञानसत्त्वेपि अनुमितेः न विरोधः। अथ च पाषाणमयो अग्निमान् इति ज्ञानसत्त्वेपि अनुमितेः न विरोधः। अत्र अनुमितिः द्विविधा भवति। अत्र पुनः अत्र इदं बोध्यम्। अनुमितिः द्विविधा भवति। एका पक्षतावच्छेदकावच्छेदेन अनुमितिः, अपरा पक्षतावच्छेदक सामानाधिकरणेन अनुमितिः। यत्र पक्षतावच्छेदक व्यापकत्वं साध्य संसर्गे वा भासते तत्र पक्षतावच्छेदकावच्छेदेन अनुमितिः इति उच्यते। तत् सारल्येन अवगतार्थम् एवं वक्तुं शक्यते। यत्र पक्षतावच्छेदकाश्रये यावत् पक्षोद्देश्यक साध्य विधेयकानुमितिः भवति तत्र पक्षतावच्छेदकावच्छेदेन अनुमितिः। यथा पर्वतत्वाश्रये यावत् पर्वतोद्देश्यक वन्य विधेयकानुमितिः यत्र भवति सा अनुमितिः पक्षतावच्छेदकावच्छेदेन अनुमितिः। यत्र च पर्वतत्वाश्रये यत्किंचित् पर्वतोद्देश्यक वन्य विधेयकानुमितिः भवति तत्र पक्षतावच्छेदक सामानाधिकरणेन अनुमितिः। एवमेव सिद्धि अपि द्विविधा भवति। पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः, पक्षतावच्छेदक सामानाधिकरणेन साध्यसिद्धिः। यत्र च पक्षतावच्छेदकाश्रये यावत् पर्वत विशेष्यक वन्य प्रकारक निश्चयो भवति तत्र पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः भवति। यत्र च पक्षतावच्छेदकाश्रये यत्किंचित् पर्वत विशेष्यक वन्य प्रकारक निश्चयो भवति तत्र पक्षतावच्छेदक सामानाधिकरणेन सिद्धिः इति उच्यते। प्रकृते पर्वतत्वाश्रये यावत् पर्वतोद्देश्यक वन्य विधेयकानुमितिं प्रति पर्वतत्वाश्रये यावत् पर्वत विशेष्यक वन्य प्रकारक निश्चयः प्रतिबंधको भवति। अर्थात पक्षतावच्छेदकावच्छेदेन अनुमितिं प्रति पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः प्रतिबंधिका भवति। एवंच यत्र पक्षतावच्छेदकाश्रये पर्वतत्वाश्रये यत्किंचित् पर्वतोद्देश्यक वन्य विधेयक अनुमितिः भवति पक्षतावच्छेदक सामानाधिकरणेन अनुमितिः। तं प्रति पर्वतत्वाश्रये यावत् पर्वत विशेष्यक वन्य प्रकारक निश्चयोपि प्रतिबंधकः भवति। अथ च पर्वतत्वाश्रये यत्किंचित् पर्वत विशेष्यक वन्य प्रकारक निश्चयोपि प्रतिबंधको भवति। अर्थात यत्र सामानाधिकरणेन अनुमितिः पक्षतावच्छेदक सामानाधिकरणेन अनुमितिः तदर्थं तु पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः अपि प्रतिबंधिका भवति, पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः अपि प्रतिबंधिका भवति। यत्र तु पक्षतावच्छेदकावच्छेदेन अनुमितिः तत्र तु पक्षतावच्छेदकावच्छेदेनैव साध्यसिद्धिः प्रतिबंधिका भवितुमर्हति। इदमेव तत्र मूले लिखितमस्ति। परन्तु पक्षतावच्छेदक सामानाधिकरणेन साध्यसिद्धावपि तदवच्छेदेन नाम पक्षतावच्छेदकावच्छेदेन अनुमितिर्दर्शनात् पक्षतावच्छेदकावच्छेदेन अनुमितिं प्रति पक्षतावच्छेदकावच्छेदेन साध्यसिद्धेः एव प्रतिबंधिका। अर्थात् तत्रापि सिद्धिविशेष्यैव प्रतिबंधिका भवति।
पक्षतावच्छेदक सामानाधिकरणेन यत्र अनुमितिः भवति तम् अनुमितिं प्रति तु सिद्धिमात्रं विरोधी। सिद्धिमात्रं विरोधी नाम यत्र पक्षतावच्छेदक सामानाधिकरणेन अनुमितिः भवति तत्र पक्षतावच्छेदक सामानाधिकरणेन सिद्धिः अपि प्रतिबन्धिका भवति, पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः अपि प्रतिबन्धिका भवति। तदेव अत्र लिखितमस्ति। अत्र उच्यते सिसाधैषा विरह विशिष्ट सिद्धभावः पक्षता इति पक्षतायाः लक्षणमस्ति। अत्र उच्यते सिसाधैषा विरह विशिष्ट सिद्धभावः पक्षता, अर्थात यत्र साध्य सिद्धिः भवति तत्र अनुमितेः उत्पत्तिः न भवति। यथा साध्य सिद्धि सत्त्वे अनुमितेः न जायते तथैव प्रत्यक्ष सामग्री सत्त्वेपि अनुमितेः उत्पत्तिः न भवति। अतः यथा साध्य सिद्धिः अनुमितिं प्रति प्रतिबन्धिका तथैव प्रत्यक्ष सामग्री अपि अनुमितिं प्रति प्रतिबन्धिका भवति। तथा च सिसाधैषा विरह विशिष्ट सिद्धभावः यथा पक्षता तथैव सिसाधैषा विरह विशिष्ट प्रत्यक्ष सामग्र्य भावोपि पक्षता, अर्थात पक्षता कुक्षौ सिसाधैषा विरह विशिष्ट प्रत्यक्ष सामग्र्य भावस्यापि निवेशः कर्तव्यः इति यज्ञपति उपाध्यायस्य मतम्। तन्मत खण्डनाय अत्र उच्यते यत्र अयं पुरुषो न वा इत्याकारक यत्र दूरात् ऊर्ध्वव्यक्तेः दर्शने सति अयं पुरुषो न वा इति संशयः, तदनन्तरक्षणे पुरुषत्वव्याप्य करादिमान् अयम् इति विशेषदर्शनं, तत्र इंद्रिय सन्निकर्षरूप प्रत्यक्ष सामग्र्याः सत्वात् प्रत्यक्ष सामग्री अनुमितिं प्रति प्रतिबन्धिका भवति। अतः तत्र अनुमितेः उत्पत्तिः न भवति, अपि तु तत्र पुरुषस्य प्रत्यक्षमेव भवति। अतः सिसाधैषा विरह विशिष्ट सिद्धभाव तत्र यज्ञपति उपाध्यायस्य मतमासीत् सिसाधैषा विरह विशिष्ट सिद्धि प्रत्यक्ष सामग्र्योः अन्यतरस्य अभावः पक्षता। अर्थात पक्षता कुक्षौ एव प्रत्यक्ष सामग्र्य भावस्यापि प्रवेशो अस्ति। तन्मत खण्डनाय अत्र उच्यते यत्र प्रत्यक्ष सामग्री वर्तते तत्र अनुमितिः न भवति। अर्थात यत्र अयं पुरुषो न वा इति संशयः, तदनन्तरं पुरुषत्वव्याप्य करादिमान् अयम् इति विशेषदर्शनं वर्तते। इदं च विशेषदर्शनं पुरुषत्वव्याप्य करादिमान् अयमिति ज्ञानं संशयोत्तरं विशेषदर्शनविधया प्रत्यक्षस्य सामग्री अस्ति, परामर्शविधया अनुमिति सामग्री अस्ति। तर्हि समान विषयक प्रत्यक्ष सामग्री अपि अस्ति, समान विषयक अनुमिति सामग्री अपि अस्ति। यत्र समान विषयक प्रत्यक्ष सामग्री अस्ति, समान विषयक प्रत्यक्ष सामग्री समान विषयक अनुमितिं प्रति प्रतिबन्धिका भवति। अतो अत्र अनुमितेः उत्पत्तिः न भवति, पुरुषस्य प्रत्यक्षमेव भवति। अतः पक्षता कुक्षौ प्रत्यक्ष सामग्र्य भावस्य प्रवेशः करणीयः इति उपाध्यायस्य मतम्। अत्र उच्यते प्रत्यक्ष सामग्र्य भावस्य पक्षता कुक्षौ प्रवेशापेक्षया प्रत्यक्ष सामग्र्याः स्वातन्त्र्येण प्रतिबन्धकत्वं स्वीकर्तव्यम्। अर्थात अनुमितिं प्रति प्रत्यक्ष सामग्री प्रतिबन्धिका सिसाधैषा विरह विशिष्ट प्रत्यक्ष सामग्री प्रतिबन्धिका भवति, अथ च सिसाधैषा विरह विशिष्ट सिद्ध प्रत्यक्ष सामग्र्य भावः स्वातन्त्र्येण कारणं भवति। इदमेव तत्र मूले लिखितमस्ति
यत्र अयं पुरुषो न वा इति संशयानन्तरं पुरुषत्वव्याप्यकरादिमान् अयम् इति ज्ञानं तत्र असत्याम् अनुमित्सायां पुरुषस्य प्रत्यक्षं भवति। अर्थात् यदि अनुमित्सा नास्ति तदैव पुरुषस्य प्रत्यक्षं भवति। सत्याम् यदि अनुमित्सा अस्ति चेत् तत्र तु अनुमितिः भवत्येव। न तु तत्र असत्याम् अनुमित्सायां पुरुषस्य प्रत्यक्षं भवति, न तु अनुमितिः। अतः अनुमित्सा विरह विशिष्ट समान विषयक प्रत्यक्ष सामग्री कामिनी जिज्ञासादिवत् स्वातंत्र्येण प्रतिबंधिका। अर्थात प्रत्यक्ष सामग्री भावस्य पक्षता कुक्षौ प्रवेशापेक्षया तस्य स्वातंत्र्येण प्रत्यक्ष सामग्री भावस्य कारणं स्वीकर्तव्यं, प्रत्यक्ष सामग्र्याः स्वातंत्र्येण प्रतिबंधिका स्वीकर्तव्या। तत्र पुनः उच्यते यदि अनुमितिं प्रति प्रत्यक्ष सामग्री स्वातंत्र्येण प्रतिबंधिका भवति चेत् यत्र भिन्न विषयक प्रत्यक्ष सामग्री अस्ति, भिन्न विषयक अनुमिति सामग्री अस्ति, तत्र प्रत्यक्ष सामग्र्याः वर्तमानत्वात् तत्रापि अनुमितिः न स्यात्। भवति च तत्र अनुमितिः। एतदर्थं तादृशावस्थायां भिन्न विषयक प्रत्यक्ष सामग्री भिन्न विषयक अनुमितिं प्रति प्रतिबंधिका न भवति इति स्वीकर्तव्यम्। तथा च अनुमित्सा प्रत्यक्ष इच्छा विरह विशिष्ट, अतएव तत्र मूले लिखितमस्ति प्रत्यक्ष इच्छा विरह विशिष्ट भिन्न विषयक अनुमिति सामग्री प्रत्यक्षं प्रति प्रतिबंधिका भवति। तदेव लिखितम्। एवं परामर्शानन्तरं विना प्रत्यक्ष इच्छां पक्षादेः प्रत्यक्षानुत्पत्तेः प्रत्यक्ष इच्छा विरह विशिष्टानुमिति सामग्री भिन्न विषयक प्रत्यक्षे प्रतिबंधिका। अतः यत्र भिन्न विषयक अनुमिति सामग्री अस्ति, भिन्न विषयक प्रत्यक्ष सामग्री भवति, तत्र भिन्न विषयक अनुमितिः एव भवति, न तु तत्र प्रत्यक्षम्। तथा च पक्षतायाः लक्षणं भविष्यति सिसाधैषा विरह विशिष्ट सिद्ध भाव रूपा पक्षता। इदमेव पक्षता लक्षणम् इति संक्षेपः। धन्यवादः डॉक्टर दुर्गेश महोदयाय। इदानीं पक्षतायाः परिष्कारः आचार्येण बहु सरलया भाषया कृतः। अयं विषयः कठिनः। पक्षतायाः तद्विषये शीघ्रमेव बुद्धिः न प्रसरति, यस्य पूर्वं संस्कारः न भवति। परन्तु कठिनोपि अयं ग्रन्थः तेन सरलतया प्रतिपादितः। अतः धन्यवादार्हः आचार्यः। गौरवास्पदम् एतद् कार्यमस्ति यद् ईदृशः आचार्यः अत्र वर्तते। ग्रन्थानां सम्यक्तया स्फुरणं च विहितम्। अतः पौनः पुन्येन आचार्यम् अहं धन्यवादम् अर्पयामि। इदानीं ये खलु सम्बद्धाः प्रतिभागिनः सन्ति, ते यदि प्रश्नान् प्रष्टुम् इच्छन्ति ते पृच्छन्तु। यदि क्वचित् क्लेशः अस्ति, अनन्तरं यदि विषयः स्पष्टः साधुरेव चैट् मध्ये वक्तुं शक्नुवन्ति। प्रायशः शताधिकाः अत्र प्रतिभागिनः दृश्यन्ते। अद्य चतुर्थदिवसस्य कार्यशाला अद्य आसीत्। सम्यक् रूपेण एषा चतुर्थदिवसीया कार्यशाला इदानीं समाप्तिं गच्छति। परन्तु अस्मिन् अवसरे आचार्याः
अध्यापनस्य प्रमाणभूताः मूल मूल आचार्याः एवं अस्माकं कुलपतिवर्याः एवञ्च अस्याः कार्यशालायाः ते एव बीजभूताः सन्ति। किञ्च अस्य विश्वविद्यालयस्य गौरवभूताः सभाध्यक्ष महोदयाः, कुलपतिवर्याः, सभाध्यक्षाः इदानीम् अस्माकं समक्षं वर्तन्ते। यदि यदि तत्र कश्चन प्रस्तावः अस्ति अथवा काचित् त्रुटिः जाता, भवन्तः उपदिशन्तु, सन्दिशन्तु, आदिशन्तु। भवन्तः पूज्याः कुलपतिवर्याः अत्र अस्मान् स्वकीयैः शब्दैः किञ्चित् सम्बोधयन्तु इत्यहं प्रार्थये। धन्यवादः। बहु सम्यक् अद्यापि कार्यशालाध्यापनं सम्पन्नम्। अतीव गम्भीरः दुरूहश्च विषयः अयं पक्षतायाः। द्रव्यन्यायशास्त्रे दुरूहेषु विषयेषु अन्यतमः अयं भवति। तत्र अस्मिन् ग्रन्थे यद्यपि सिद्धान्तपक्षतायाः एव उपक्रमः शिशादैशया शून्या सिद्धिर्यत्र न विद्यते स पक्षः तत्र वृत्तित्वज्ञानादनुमितिर्भवेत् इत्यादिना कृतः, तथापि शास्त्रेषु पूर्वपक्षपक्षतालक्षणमपि महता प्रबन्धेन प्रतिपादितं। तत्र प्राचीनाः नैयायिकाः साध्यसंशयस्य पक्षतात्वं स्वीकुर्वन्ति। तन्मतं खण्डितं नवीनैः। एतदेव उक्तं यत् संशयः अनुमितिं प्रति अनुकूलः अवश्यं भवति। यतोहि यावत्पर्यन्तं साध्यनिश्चयः यदि भवति तर्हि अनुमितिः न भविष्यति। साध्यनिश्चयः अनुमितिं प्रति प्रतिबन्धकः भवति। यतोहि साध्यनिश्चये जाते अनुमानप्रक्रिया निष्फला भवति। साध्यनिश्चयार्थमेव खलु अनुमानस्य प्रक्रिया। यदि साध्यनिश्चयः पूर्वमेव प्रकारान्तरेण संवृत्तः तर्हि अनुमानप्रक्रिया विफला भवति। तस्मात् साध्यनिश्चयः अनपेक्षितः इति सर्वैः जनैः स्वीक्रियते। प्राचीनास्तु वदन्ति साध्यनिश्चयः अनपेक्षितः इत्युक्तौ यत्र साध्यनिश्चयः न भवति तत्र साध्यसन्देहः न भवितव्यम्। तथा च पक्षः साध्यवान् न वा इति सन्देहे विद्यमाने एव अनुमितिः भविष्यति इति तेषाम् अभिप्रायः भवति। पक्षे साध्यस्य स्थितिः सत्ता नितान्तम् अपेक्षिता। यदि पक्षे साध्यस्य सत्ता नास्ति चेत् तत्र अनुमानप्रक्रिया जयामाना अनुमितिः अप्रमात्तिका भविष्यति। अतः साध्यस्य सत्ता अपेक्षिता। हेतोरपि पक्षे सत्ता अपेक्षिता, परन्तु द्वयोर्मध्ये इयान् भेदः यत् साध्यस्य सत्ता अपेक्षिता चेदपि तस्य अनिश्चयः अपेक्षितः, अनिश्चयः आवश्यकः। निश्चयः भवति चेत् अनुमितिः न भवति। हेतुस्तु यथा सत्ता अपेक्षिता तथैव निश्चयोऽपि अपेक्षिता। यदि निश्चयः नास्ति चेत् अनुमितिः न भविष्यति। अयमेव भेदः हेतुसाध्ययोर्मध्ये अस्ति। द्वयोरपि सत्ता हेतौ पक्षे अपेक्षिता, परन्तु एकस्य अनिश्चयः अपेक्षितः, एकस्य निश्चयः अपेक्षितः। प्राचीनास्तु अनिश्चयपदेन संशयं स्वीकुर्वन्ति, परन्तु तन्मतं ते नवीनैयायिकाः निराकुर्वन्ति। यत् कारणं तदेव भवति यत् कार्यस्य पूर्वं नियमेन वर्तते। बहुषु स्थलेषु तादृशी अनुमितिर्दृश्यते यत्र संशयः नास्ति चेदपि अनुमितिर्जायते। यथा घनगर्जितेन मेघानुमानं, घनगर्जनं श्रुत्वा मेघस्य अनुमितिर्जायते। तत्र सन्देहः नास्ति, सन्देहं विनापि अनुमितिर्जायते। एवं अनपेक्षितानुमानस्थलेपि, अनपेक्षितानुमानं नाम
कश्चन विषयः अस्माकं पूर्वतः अपेक्षितो नास्ति, तदानीमेव सः केनचित् प्रकारेण अनुमीयते, अनुमानविषयः भवति, तत्र ततः पूर्वं सन्देहः नैव अस्ति। अतः सन्देहरूपकारणस्य अभावेपि, सन्देहस्य अभावेपि यदि अनुमितिर्जायते चेत् सन्देहः कारणं नास्ति इति कृत्वा नव्यनैयायिकैः तस्य खण्डनं कृतं। तदनन्तरम् अनिश्चयं निश्चयाभावत्वेन स्वीकृत्य साध्यनिश्चयाभावः पक्षता इति उपस्थापितम्। इदमेव मुख्यतः पक्षतायाः स्वरूपं साध्यनिश्चयस्य अभावः। परन्तु बहुषु स्थलेषु एवं दृश्यते यत् कस्यापि साध्यनिश्चयः अस्ति, पर्वते वह्निं सः जानाति, निश्चिनोति, तथापि तस्य मनसि इच्छा आगता अहम् अनुमानेनापि वह्नेः ज्ञानं कुर्यामिति। तथा स्थले पुनरपि अनुमितिरेव जायते। अतः तादृशस्थले निश्चयः, साध्यनिश्चयः प्रतिबन्धको न भवति। एतदर्थं किमुक्तं, निश्चयः, साध्यनिश्चयः कीदृशः प्रतिबन्धकः? अनुमितीच्छा अभावविशिष्टः। यत्र अनुमितीच्छा नास्ति, साध्यनिश्चयस्य अस्ति, तादृश एव साध्यनिश्चयः प्रतिबन्धको भवति, तादृशस्यैव साध्यनिश्चयस्य अभावः कारणं भवति इति रीत्या पक्षतायाः हृदयम् अस्ति। तत् हृदयम् अत्र महता प्रबन्धेन विश्वनाथ पञ्चानन महाभागैः अत्यन्तं रमणीयया पद्धत्या उपपादितम्। एञ्च अंशः अनुसन्धित्सूनां शास्त्रे व्युत्पत्तिं लब्धुम् इच्छुकानां जनानां कृते अत्यन्तम् उपयोगी भवति। स्वयं विषयः अद्य अस्माकं विश्वविद्यालयस्य नवनियुक्तेन न्यायाध्यापकेन दुर्गेश पाठक महाभागेन उपपादितः। अत्यन्तं सन्तोषः अस्माकम्। इतोपि स्पष्टतां सः शनैः शनैः प्राप्स्यति। इतोपि व्युत्पत्तिम् आसाद्य छात्राणाम् उपकारं विधास्यति। अहं भगवन्तं विश्वनाथं मातरम् अन्नपूर्णाञ्च तस्य सर्वतो भद्राय प्रार्थये। एवमेव भवन्तः श्रद्धावन्तः भूत्वा आगामि दिवसेष्वपि याः चर्चाः भविष्यन्ति, ये पाठाः भविष्यन्ति, तत्र सश्रद्धं समवेता भूत्वा स्वात्मलाभं कुर्वन्तु इति निवेदयामि। सर्वानपि धन्यवादैर्महयित्वा श्वः पुनः 3:00 एव अत्यन्तं विद्वांसः तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य न्याय वेदान्तादिशास्त्रे निपुणाः विद्वांसः, शास्त्रार्थ निपुणाः, प्रोढपत्रादिषु कृतभूरिपरिश्रमाः कुप्पा विश्वनाथ शर्माणः श्वः परश्वश्च श्वः कुञ्जबिहारी करोति। श्वः कुञ्जबिहारी द्विवेदी महोदयः सोऽपि अस्मिन्नेव विश्वविद्यालये नवनियुक्तः प्राध्यापकः। सः हेत्वाभासस्य सामान्यलक्षणम् उपक्रम्य व्याख्यानं करिष्यति। परश्वः तदन्ते च अन्तिमे च दिने विश्वनाथ शर्माणः करिष्यन्ति। इति अवशिष्टे दिनत्रयेपि भवन्तः सर्वे एवमेव सश्रद्धम् उपस्थाय आत्मलाभं कुर्वन्तु इति प्रार्थये। धन्यवादः पूज्येभ्यः आचार्येभ्यः कुलपतिवर्येभ्यः। इदानीं ये खलु समुपस्थिताः सर्वान् अपि आभीक्षणेन अहं धन्यवादान् अर्पयामि। अतः अद्यतनः कार्यक्रमः अत्रैव समाप्तः। पुनः 3:00 श्वः कार्यशाला प्रचलिष्यति। भवन्तः आगच्छन्तु। इतोप्यधिकाः आगच्छन्तु, जनान् वदन्तु यत् अयं स्मरणीयः अवसरः, सर्वेपि आगच्छन्तु। अतः इदानीम् अत्रैव अस्याः कार्यशालायाः समाप्तिः सभाध्यक्षाणां कुलपतिवर्याणाम् आज्ञया भवति इति पुनः सर्वेभ्यः धन्यवादं समर्प्य इदानीं शान्तिपाठं कुर्मः। ओम
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादाः। अस्तु।